नमस्ते मित्राणि सर्वे कथं सन्ति सम्यक् सन्ति इति चिन्तयामि। अद्य विरामः अस्ति अस्माकं परिसरे, परन्तु कश्चन कार्यक्रमः प्रचल्यमानम् इति अहं चिन्तयामि। कुतः नाम सर्वत्र केसरीध्वजादिकं स्थापितमस्ति, द्रष्टुं शक्नुवन्ति, इदानीं दर्शयामि। अतः अत्र अग्रजः गच्छन् अस्ति, तं पृच्छामः कः कार्यक्रमः प्रचलति इति। नमो नमः भ्राता। नमो नमः। अद्य कश्चन कार्यक्रमः प्रचलति वा? अयि भो, भवान् न जानाति? न। अद्य अस्माकं परिसरे स्वामी विवेकानन्दस्य जयन्ती उपलक्ष्ये अखिलभारतीयविद्यार्थिपरिषदस्य तत्त्वावधानेन एकः कार्यक्रमः आयोजितः अस्ति। ओ एवं वा? ओहो। ए भोः, शीघ्रम् आगच्छतु। झटिति चलतु भो, जायमानः चलतु। अस्तु अस्तु, आगच्छामि। अस्तु मित्राणि, अद्य अस्माकं परिसरे तु विवेकानन्दजयन्तीनिमित्तं कश्चन कार्यक्रमः आयोजितः अस्ति। एवमेव भवन्तः अपि कुत्र वा भवन्तु नाम, परन्तु विवेकानन्दानां यद् तेषां जीवने ते किं किं साधनं कृतवन्तः तस्य स्मरणाय विवेकानन्दजयन्ती क्रियते। अतः भवन्तः अपि गत्वा भवतां परिसरेषु उत ग्रामेषु कुर्वन्तु इति वदन् पुनः मिलामः। अतः जय विवेकानन्द इति टिप्पण्यां कमेण्ट् कुर्वन्तु। पुनः मिलामः, तावता राम राम।